ओं श्री विष्णु अष्टोत्तरशतनामावलिः। ओं कृष्णाय नमः। ओं केशवाय नमः। ओं केशिशत्रवे नमः। ओं सनातनाय नमः। ओं कंसारये नमः। ओं धेनुकारये नमः। ओं शिशुपालरिपवे नमः। ओं प्रभवे नमः। ओं यशोदानन्दनाय नमः। ओं शौरये नमः। ओं पुण्डरीकनिभेक्षणाय नमः। ओं दामोदराय नमः। ओं जगन्नाथाय नमः। ओं जगत्कर्त्रे नमः। ओं जगत्प्रियाय नमः। ओं नारायणाय नमः। ओं बलिध्वंसिने नमः। ओं वामनाय नमः। ओं अदितिनन्दनाय नमः। ओं विष्णवे नमः। ओं यदुकुलश्रेष्ठाय नमः। ओं वासुदेवाय नमः। ओं वसुप्रदाय नमः। ओं अनन्ताय नमः। ओं कैटभारये नमः। ओं मल्लजिते नमः। ओं नरकान्तकाय नमः। ओं अच्युताय नमः। ओं श्रीधराय नमः। ओं श्रीमते नमः। ओं श्रीपतये नमः। ओं पुरुषोत्तमाय नमः। ओं गोविन्दाय नमः। ओं वनमालिने नमः। ओं ऋषिकेशाय नमः। ओं अखिलार्थिघ्ने नमः। ओं नृसिंहाय नमः। ओं दैत्यशत्रवे नमः। ओं मत्स्यदेवाय नमः। ओं जगन्मयाय नमः। ओं भूमिधारिणे नमः। ओं महाकूर्माय नमः। ओं वराहाय नमः। ओं पृथिवीपतये नमः। ओं वैकुण्ठाय नमः। ओं पीतवाससे नमः। ओं चक्रपाणये नमः। ओं गदाधराय नमः। ओं शङ्खभृते नमः। ओं पद्मपाणये नमः। ओं नन्दकिने नमः। ओं गरुडध्वजाय नमः। ओं चतुर्भुजाय नमः। ओं महासत्त्वाय नमः। ओं महाबुद्धये नमः। ओं महाभुजाय नमः। ओं महातेजसे नमः। ओं महाबाहुप्रियाय नमः। ओं महोत्सवाय नमः। ओं प्रभवे नमः। ओं विश्वक्सेनाय नमः। ओं श्राङ्घिणे नमः। ओं पद्मनाभाय नमः। ओं जनार्दनाय नमः। ओं तुलसीवल्लभाय नमः। ओं अपराय नमः। ओं परेशाय नमः। ओं परमेश्वराय नमः। ओं परमक्लेशहारिणे नमः। ओं परत्र सुखदाय नमः। ओं परस्मै नमः। ओं हृदयस्थाय नमः। ओं अम्बरस्थाय नमः। ओं मयाय नमः। ओं मोहदाय नमः। ओं मोहनाशनाय नमः। ओं समस्तपातकध्वंसिने नमः। ओं महाबलबलान्तकाय नमः। ओं रुक्मिणीरमणाय नमः। ओं रुक्मिप्रतिघ्नाखण्डनाय नमः। ओं महते नमः। ओं दामोद्धाय नमः। ओं क्लेशहारिणे नमः। ओं गोवर्धनधराय नमः। ओं हरये नमः। ओं पूतनारये नमः। ओं मुष्टिकाराय नमः। ओं यमलार्जुनभञ्जनाय नमः। ओं उपेन्द्राय नमः। ओं विश्वमूर्तये नमः। ओं व्योमपादाय नमः। ओं सनातनाय नमः। ओं परमात्मने नमः। ओं परब्रह्मणे नमः। ओं प्रणतार्थिविनाशाय नमः। ओं त्रिविक्रमाय नमः। ओं महामायाय नमः। ओं योगविदे नमः। ओं विश्रश्रवसे नमः। ओं श्रीनिधिये नमः। ओं श्रीनिवासाय नमः। ओं यज्ञभोक्त्रे नमः। ओं सुखप्रदाय नमः। ओं यज्ञेश्वराय नमः। ओं रावणारये नमः। ओं प्रलम्भग्नाय नमः। ओं अक्षयाय नमः। ओं अव्ययाय नमः। ओं इति श्री विष्णु अष्टोत्तर शतनामावलिः सम्पूर्णम्।